अथैकोनत्रिंशः सर्गः। एतत्तु वचनम् श्रुत्वा सीता रामस्य दुःखिता प्रसक्ताश्रुमुखी मन्दमिदम् वचनमब्रवीत्। ये त्वया कीर्तिता दोषा वने वस्तव्यताम् प्रति गुणानित्येव तान् विद्धि तव स्नेहपुरस्कृता। मृगाः सिंहा गजाश्चैव शार्दूलाः शरभास्तथा चमराः स्रमराश्चैव ये चान्ये वनचारिणः अदृष्टपूर्वरूपद्वात् सर्वे ते तव राघव। रूपम् दृष्ट्वापसर्पेयुस्तव सर्वे हि बिभ्यति। त्वया च सह गन्तव्यम् मया गुरुजनाज्ञया त्वद्वियोगेन मे राम त्यक्तव्यमिह जीवितम्। न हि माम् त्वत्समीपस्थामपि शक्नोऽपि राघव। सुराणामीश्वरः शक्तः प्रदर्शयितुमोजसा पतिहीना तु या नारी न सा शक्ष्यति जीवितुम्। काममेवम् विधम् राम त्वया मम निदर्शितम् अथापि च महाप्राज्ञब्राह्मणानाम् मया श्रुतम्। पुरा पितृगृहे सत्यम् वस्तव्यम् किल मे वने लक्षणिभ्यो द्विजातिभ्यः श्रुत्वाहम् वचनम् गृहे। वनवासकृतोत्साह नित्यमेव महाबला आदेशो वनवासस्य प्राप्तव्यः समया किल। सा त्वया सह भर्त्राहम् यास्यामि प्रियनान्यथा कृतादेशा भविष्यामि गमिष्यामि त्वया सह। कालश्चायम् समुत्पन्नः सत्यवान् भवतु द्विजः वनवासे हि जानामि दुःखानि बहुधा किल। प्राप्यन्ते नियतम् वीरपुरुषैरकृतात्मभिः कन्यया च पितुर्गेहे वनवासः श्रुतो मया। भिक्षिण्याश्रमवृत्ताया मम मातुरिहाग्रतः प्रसादितश्च वै पूर्वम् त्वम् मे बहुतिथम् प्रभो। गमनम् वनवासस्य काङ्क्षितम् हि सह त्वया कृतक्षणाहम् भद्रन्ते गमनम् प्रति राघव। वनवासस्य शूरस्य मम चर्या हि रोचते शुद्धात्मन् प्रेम भावाद्धि भविष्यामि विकल्मषा। भर्तारमनुगच्छन्ति भर्ता हि परदैवतम् प्रेत्य भावे हि कल्याणः सङ्गमो मे सदा त्वया। श्रुतिर्हि श्रूयते पुण्या ब्राह्मणानाम् यशस्विनाम् इह लोके च पितृभिर्या स्त्री यस्य महाबला अद्भिर्दत्ता स्वधर्मेण प्रेत्य भावेऽपि तस्य सा। एवमस्मात् स्वकाम् नारीम् सुवृत्ताम् हि पतिव्रताम् नाभिरोचयसे नेतुम् त्वम् माम् केनेह हेतुना। भक्ताम् पतिव्रताम् दीनाम् माम् समाम् सुखदुःखयोः नेतुमर्हसि काकुत्स्थसमानसुखदुःखिनीम्। यदि माम् दुःखितामेवम् वनम् नेतुम् न चेच्छसि विषमग्निम् जलम् वाहमास्थास्ये मृत्युकारणात्। एवम् बहुविधम् तम् सा याचते गमनम् प्रति नानुमेने महाबाहुस्ताम् नेतुम् विजनम् वनम्। एवमुक्ता तु सा चिन्ताम् मैथिली समुपागता स्नापयन्तीव गामुष्णैरश्रुभिर्नयनच्युतैः चिन्तयन्तीम् तदा ताम् तु निवर्तयितुमात्मवान्। क्रोधाविष्टाम् तु वैदेहीम् काकुत्स्थो बह्वसान्तयत्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 29 सर्गः।